एकादशस्कन्धः अथ पञ्चविंशोऽध्यायः 25th chapter श्लोका 1 श्रीभगवानुवाच उडानाम समिश्राणाम् पुमान्येन यथा भवेत् तन्मे पुरुषवर्येदम् उपधारय शंसतः तन्मे पुरुषवर्येदम् उपधारय शंसतः श्रीभगवानुवाच पुराणानि समिश्राणाम् पुमान्येन यथा भवेत् तन्मे पुरुषवर्येदम् उपधारय शंसतः शमोदमस्ति तिक्षेक्षा तपःसत्यं दया स्मृतिः तुष्टिः त्यागो स्पृहः श्रद्धा प्रीर्दयादिस्वनिर्वृत्तिः काम ईहामदः कृष्णा स्तम्भ आशीर्भिदा सुखम् मदोत्साहो यशः प्रीतिः आस्यं वीर्यं बलोद्यमः क्रोधो लोभो नृतं हिंसा याञ्छ्यादम्भक्लमक्कलिः शोकमोहं विषादार्तिं निद्राशाभीरनुद्यमः सत्त्वस्य रजसश्चैताः समतश्चानुपूर्वशः वृत्तयो वर्णितः प्रायाः सन्निपातमथो शृणु समश्चानुपूर्वशः
भूतस्त्वहमिति ममेति उद्धवया मतिः व्यवहार सन्निपातः मनोमत्रेन्द्रियासुभिः धर्मे च अर्थे च कामे च यदा सौ परिनिष्ठितः गुणानां सन्निकर्षोऽयं श्रद्धारतिधनावहः प्रवृत्तिलक्षणे निष्ठा पुमान्यर्हि गृहाश्रमे स्वधर्मे चानुतिष्ठेत गुणानां समितिर्हि सा पुरुषं सत्त्वसंयुक्तम् अनुमीयाच्छमादिभिः कामादिभिरजो युक्तम् क्रोधाद्यैस्तमसायुतम् यदा भजति मां भक्त्या निरपेक्षस्व कर्मभिः तं सत्त्वः प्रकृतिं विद्यात् पुरुषं स्त्रियमेव वा यदा आशिष आशास्य मां भजेत स्वकर्मभिः तं
रजः प्रकृतिं विद्यां दिशामाशास्य तामसम् प्रकृतिं विद्या समासास्य तामसम् तमरजः प्रकृतिं विद्या समासास्य तामसम् ताराचराचरास्य मानवये सर्वकर्मणे तमरजः प्रकृतिं विद्या समासास्य तामसम् तत्त्वं रजस्तम इति गुणा जीवस्य नैव मे चित्तजायैस्तु भूतानां सज्जमानो निबध्यते यदेतरो जयेत् सत्त्वं भास्वरं विशदं शिवम् तदा सुखेन युज्येत धर्मज्ञानादिभिः पुमान् यदा जयेतमस्तत्त्वं रजस्सङ्गं भिदाचलम् तदा दुःखेन युज्येत कर्मणा यशसा स्त्रिया यदा जयेत्तमस्सत्त्वं रजस्सङ्गं विदाचलम् तदा दुःखेन युज्येत कर्मणा यशसा स्त्रिया यदा जयेद्रजः सत्त्वं तमो मूढं लयं जडम् युज्येत शोकमोहाभ्यां निद्रया हिंसयाशया यदा चित्तं प्रसीदेत इन्द्रियाणां च निर्वृतिः चित्तं प्रसीदेत इन्द्रियाणां च निर्वृतिः यदा चित्तं प्रसीदेत इन्द्रियाणां च निर्वृतिः देहे भयं मनोसङ्गं तत्सत्त्वं विद्धि मत्पदम् यदा चित्तं प्रसीदेत इन्द्रियाणां च निर्वृतिः
विकुर्वन् क्रियया चाधीः अनिर्वृत्तिश्च चेतसा गात्रा स्वास्थ्यं मनोभ्रान्तम् रज एतैर्निशामय एतच्चित्तं विलीयेत चेतसो ग्रहणे क्षमम् मनो नष्टं तमो ग्लानिः तमसस्तदुपाधर वेधमाने गुणे सत्त्वे देवानां बलमेधते असुराणां च रजसि तमसि उद्धव रक्षसाम् तत्त्वाजागरणं विद्यात् रजसा स्वप्नमादिशेत् प्रस्वापं तमसा जन्तोः तुरीयं त्रिषु सन्ततम् उपर्युपरि गच्छन्ति तत्त्वेन ब्राह्मणा जनाः तमसाधोत आमुख्यात् रजसान्तरचारिणः तत्त्वे प्रलीना स्वर्यान्ति नरलोकं रजोदयाः सत्त्वे प्रलीना स्वर्यान्ति
मायास्तु निरयम् यान्ति मामेव निर्गुणाः मदर्पणं निष्फलं वा सात्विकं निज कर्म तत् राजसं फलसंकल्पं हिंसाः प्रायादि तामसम् कैवल्यं सात्विकं ज्ञानं रजो वैकल्पिकं च यत् प्राकृतं तामसं ज्ञानं मन्निष्ठं निर्गुणं स्मृतम् वनं तु सात्विको वासः रामो राजस उच्यते तामसं द्यूत सदनं मन्निकेतं तु निर्गुणम् सात्विक कारको संगी रागान्धो राजस स्मृतः तामस स्मृति विभ्रष्टः निर्गुणो मदपाश्रयः सात्विक्याध्यात्मिकी श्रद्धा कर्म श्रद्धा तु राजसी तामसी अधर्मेया श्रद्धा मत्सेवायां तु निर्गुणा
सात्विक्याध्यात्मिकी श्रद्धा कर्मश्रद्धा तामसी अहन्या श्रद्धा मत्सेवायां च निर्गुणा पथ्यं पूतमनायस्तम् आहार्यं सात्विकं स्मृतम् आहार्यं सात्विकं स्मृतम् पथ्यं पूतमनायस्तम् आहार्यं सात्विकं स्मृतम् राजसं च इन्द्रियः प्रेष्टम् तामसं चार्पिदा शुचि सात्विकं सुखमात्मोत्थं विषयोत्थं तु राजसम् सात्विकं सुखमात्मोत्थं विषयोत्थं तु राजसम् तामसं मोहदैन्योत्थं निर्गुणं मदपाश्रयम् द्रव्यं देशः फलं कालः ज्ञानं कर्म च कारकः श्रद्धावस्था कृतिर्निष्ठा त्रैगुण्यः सर्व एव हि सर्वे गुणमया भावाः पुरुषा व्यक्तधिष्ठिताः सर्वे गुणमया भावाः पुरुषा व्यक्तधिष्ठिताः दृष्टं श्रुतमनुध्यातं बुद्ध्या वा पुरुषर्षभ सर्वे गुणमया भावाः पुरुषा व्यक्तधिष्ठिताः एतासंश्रुतयः पुंसः गुणकर्म निबन्धनाः एने मे निर्जिता सौम्य गुणा जीवेन चित्तजाः भक्तियोगेन मन्निष्ठः मद्भावाय प्रपद्यते भक्तियोगेन मन्निष्ठः
स्थिताः सौम्य पुराजीवेन चित्तयाः भक्तियोगेन मन्निष्ठाः मद्भावयुक्तवत् तस्मादेहमिमं लब्ध्वा ज्ञानविज्ञानसम्भवम् देहमिमं लब्ध्वा ज्ञानविज्ञानसम्भवम् तस्मादेहमिमं लब्ध्वा ज्ञानविज्ञानसम्भवम् गुणसङ्गं विनिर्धूय मां भजन्तु विचक्षणाः सङ्गं विनिर्धूय मां भजन्तु विचक्षणाः गुणसङ्गं विनिर्धूय मां भजन्तु विचक्षणाः तस्मादेहमिमं लब्ध्वा ज्ञानविज्ञानसम्भवम् गुणसङ्गं विनिर्धूय मां भजन्तु विचक्षणाः निस्सङ्गो मां भजेद् विद्वान् अप्रमत्तो जितेन्द्रियः मां भजेत् विद्वान् अप्रमत्तो जितेन्द्रियः निस्सङ्गो मां भजेत् विद्वान् अप्रमत्तो जितेन्द्रियः रजः रजस्तमश्चाभिजयेत् तत्त्वसंसेवया मुनिः सत्त्वसंसेवया मुनिः रजस्तमश्चाभिजयेत् सत्त्वसंसेवया मुनिः निस्सङ्गो मां भजेत् विद्वान् अप्रमत्तो जितेन्द्रियः रजस्तमश्चाभिजयेत् सत्त्वसंसेवया मुनिः तत्त्वं चाभिजयेद्युक्तः नैरपेक्षेण शन्तधीः विजयेद्युक्तः नैरपेक्षेण शान्तधीः सत्यं चाभिजयेद्युक्तः नैरपेक्षेण शान्तधीः सम्पद्यते गुणैर्मुक्तः जीवो जीवं विहाय माम् जीवो जीवं विहाय माम् सम्पद्यते गुणैर्मुक्तः जीवो जीवं विहाय माम् सत्यं चाभिजयेद्युक्तः नैरपेक्षेण शान्तधीः सम्पद्यते गुणैर्मुक्तः जीवो जीवं विहाय माम् जीवो जीव विनिर्मुक्तः गुणैश्चाशय सम्भवैः जीवविनिर्मुक्तः गुणैश्चाशय सम्भवैः जीवो जीवविनिर्मुक्तः गुणैश्चाशय सम्भवैः मयैव ब्रह्मणा पूर्णः न बहिर्नान्तरश्चरेत् ब्रह्मणा पूर्णः न मयैव ब्रह्मणा पूर्णः न बहिर्नान्तरश्चरेत् जीवो जीवविनिर्मुक्तः गुणैश्चाशय सम्भवैः मयैव ब्रह्मणा पूर्णः न बहिर्नान्तरश्चरेत् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायाम् 11 स्कन्धे 25 श्रीमद्भागवते महापुराणे